नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य रामायणस्य द्वितीयभागस्य आरम्भः क्रियते। सर्वे तावत् भवन्तः जानन्ति यत् वाल्मीकि रामायणे यवन शब्दस्य प्रयोगं वाल्मीकि वारद्वयम् एव अकरोत्। कुरु जनपदस्य उल्लेखः सर्वादौ वाल्मीकि रामायणे एव कृतः आसीत्। हस्तिनापुरस्य उल्लेखः वाल्मीकि रामायणे नास्ति। रामायणं शृङ्खलितजीवनं यापयितुं सर्वान् प्रेरयति। रामायणे आदर्शसमाजस्य वर्णना कृता अस्ति। रामायणे आदर्शसमाजस्य यद्यपि वर्णना कृता अस्ति, तद्वारा सर्वे आदर्शभूताः भवन्तु इत्यपि उपदेशं वाल्मीकि समग्रं विश्वम् एव प्रयच्छति। रामायणं वाल्मीकि श्रीरामस्य चरित्रम् आश्रित्य एव अरचयत्। रामायणस्य 4 संस्करणानि इत्युक्ते एडिशन् सम्प्रति उपलभ्यन्ते। वाल्मीकि रामायणस्य तिलकटीकायाः टीकाकारः रामवर्मा भवति। नागेशभट्टस्य रामायणटीकायाः नाम रामीया टीका अस्ति। रामायणस्य तत्त्वदीपिका टीकायाः टीकाकारः माहेश्वरतीर्थः भवति। रामायणस्य शृङ्गारभूषण टीकायाः टीकाकारः गोविन्ददासः भवति। वाल्मीकि हृदय टीकायाः टीकाकारः अहोबिलः अस्ति। रामायण तात्पर्य संग्रह टीकायाः टीकाकर्ता अप्पयदीक्षितः अस्ति। त्र्यम्बकमखीना कृतायाः रामायण टीकायाः नाम धर्माकूटटीका भवति। रामायणस्य विवेकतिलकटीकां वरदराजः एव अरचयत्। रामायणमाश्रित्य एतावत् पर्यन्तं 64 टीकाः लिखिताः सन्ति। अध्यात्मरामायणं व्यामपणी व्यरचयत्। व्यामपणी अध्यात्मरामायणं रामायण ग्रन्थम् आश्रित्य एव अरचयत्। रामायणे 7 काण्डाः सन्ति। रामायणे विद्यमानानां 7 काण्डानां नामानि इत्थं भवन्ति। यथा नंबर 1 बालकाण्डः, नंबर 2 अयोध्याकाण्डः, नंबर 3 अरण्यकाण्डः, नंबर 4 किष्किन्धाकाण्डः, नंबर 5 सुन्दरकाण्डः, नंबर 6 युद्धकाण्डः, नंबर 7 उत्तरकाण्डः इति। विराध राक्षसस्य वर्णना रामायणे अरण्यकाण्डे एव कृता अस्ति।
बिराधराक्षसं रामलक्ष्मणौ द्वौ मिलित्वा एव अमारयताम्। ऋषिभ्यः रक्षार्थं श्रीरामः सुतीक्ष्णऋषेः आश्रमे प्रतिज्ञाम् अकरोत्। श्रीरामः अगस्त्यमुनेः आश्रमाद् दिव्यास्त्रम् एव अप्राप्नोत्। श्रीरामं पंचवट्याम् उषितुम् अगस्त्यमुनिः एव प्रेरयत्। पंचवटी गमन समये श्रीरामः मार्गे जटायुना सह अमीलत्। गृध्रराजः रामायणे जटायुः भवति। पंचवट्यां लक्ष्मणः पर्णशालाम् इत्युक्ते कुटीरम् आङ्ग्लभाषायां हट् इति उच्यते निरमात्। पंचवट्यां निवासकाले पर्णशालायां सुपर्णखा एव प्राविशत्। रामलक्ष्मणौ आक्रष्टुं सुपर्णखा प्रयत्नम् अकरोत्। सुपर्णखा यदा रामलक्ष्मणौ आक्रष्टुं विफला अभवत् तदा देवी सीतां समाक्रमत् इत्युक्ते आक्रमणम् अकरोत्। सुपर्णखायाः नासिकाकर्णौ लक्ष्मणः एव चिच्छेद इत्युक्ते छेदम् अकरोत्। सुपर्णखायाः रूपं लक्ष्मणः एव विरूपम् अकारयत् इत्युक्ते असुन्दरम् अकारयत्। सुपर्णखायाः विरूपविषयं श्रुत्वा खरदूषणौ राक्षसौ रामेण सह योद्धुम् आगच्छताम्। खरदूषणौ राक्षसौ श्रीरामः एव अहनत् इत्युक्ते मारितवान्। खरदूषण राक्षसयोः श्रीरामः 14,000 सैनिकान् अमारयत्। सीताम् अपहर्तुं रावणं सर्वादौ सुपर्णखा एव प्रेरितवती। सुपर्णखा रावणस्य भगिनी आसीत्। रावणं सीतापहरणात् आदौ मारीच ऋषिः एव न्यवारयत् इत्युक्ते वारितवान्। मारीच मुनिः सुवर्णवेषं धृत्वा सीताम् अपहरणम् अकरोत्। मारीचं माया सुवर्णरूपं धर्तुं रावणः एव प्राहिणोत् इत्युक्ते प्रेरितवान्। माया सुवर्णरूपं धृत्वा मारीच ऋषिः दण्डकारण्ये प्राविशत्। दण्डकारण्ये रावणः साधु भिक्षुकरूपं धृत्वा सीताम् अपहर्तुम् आगच्छत्। सीतायै माया सुवर्ण मृगमानीय दातुं श्रीरामः माया मृगपृष्ठभागे अधावत् इत्युक्ते धावितवान्। श्रीरामस्य अन्वेषणाय सीता देवरं लक्ष्मणं प्रेषयामास इत्युक्ते प्रेषितवती। सीतां रावणः अपाहरत् इत्युक्ते अपहरणम् अकरोत्।
सीतापहरण समये मार्गे जटायुः रावणेन सार्धं संग्रामम् अकरोत्। सीतापहरणं सर्वादौ जटायुः एव अपश्यत्। रावणः सीताम् अपहृत्य लंकापुरीम् अनयत् नाम नीतवान्। रावणः सीताम् अपहृत्य लंकास्थाशोकवाटिकायाम् अस्थापयत्। इत्युक्ते लंकायां या अशोकवाटिका आसीत् तस्याम् अशोकवाटिकायां रावणः सीताम् एव स्थापितवान्। श्रीरामः सीतायाः आभूषणं दक्षिणस्याः दिशः प्राप्नोत्। सीतापहरण संवादं श्रीरामः जटायोः सकाशात् अप्राप्नोत्। जटायुः श्रीरामस्य पुरतः प्राणत्यागम् अकरोत्। जटायोः मरणात् परं श्रीरामलक्ष्मणौ तन्मार्गे कबन्धराक्षसम् अप्राप्नुताम्। इत्युक्ते प्राप्तवन्तौ। कबन्धराक्षसं श्रीरामः एव मारयामास। कबन्धराक्षसः मरणात् परं दिव्यरूपम् अधरत्। इत्युक्ते धृतवान्। श्रीरामाय कबन्धराक्षसः ऋष्यमूकपर्वतस्य मार्गं दर्शयत्। इत्युक्ते दर्शितवान्। श्रीरामं पंपा सरोवर गमन मार्गं कबन्धराक्षसः एव अवदत्। मतंगमुनेः आश्रम मार्गं श्रीरामं कबन्धराक्षस एव अकथयत्। मतंगवने शबरी श्रीरामस्य सत्कारम् इत्युक्ते स्वागतं कृतवती। पंपा सरोवरस्य निकटे शबरी श्रीरामस्य सत्कारं चकार नाम कृतवती। शबरी श्रीरामस्य पुरतः अग्नौ एव प्रविवेश। इत्युक्ते प्रवेशं कृतवती। श्रीरामस्य सम्मुखे शबरी बह्नौ इत्युक्ते अग्नौ प्राविशत्। श्रीराम लक्ष्मणौ पंपा सरोवर प्रापणात् परं वाल्मीकि रामायणस्य उत्तरकाण्डः समाप्यते। अरण्यकाण्डः रामलक्ष्मणयोः पंपा सरोवरमाप्तेः परं समाप्यते। अद्य वाल्मीकि रामायणस्य द्वितीय भागः एतावत् पर्यन्तं समाप्तः जातः। श्वः पुनः वाल्मीकि रामायणस्य तृतीय भागः आगमिष्यति। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।